पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अद्यतन पाठः दशमः पाठः गणना विषये वयं पठामः। एतस्य विषये अस्माकं ज्ञानम् अस्ति एव, किञ्चित् अस्ति, किञ्चित् अधिकज्ञानम् इदानीं वयं प्राप्नुमः। अस्तु, अहं पठामि। पुटसङ्ख्या 60 पेज् नम्बर् 60। संख्यासु लिङ्गभेदः विशेषण विशेष्य भावः। संख्या एक विशेषणं। 10 बालकाः क्रीडन्ति इत्युक्ते 10 एक विशेषणं, बालकाः विशेष्यं। एतत् सर्वम् इदानीं वयं पश्यामः। एकः बालकः, एका बालिका, एकं दूरदर्शनम्। एकः बालकः पुल्लिङ्गे, एका बालिका स्त्रीलिङ्गे, एकं दूरदर्शनं नपुंसकलिङ्गे। समानमेव। द्वौ युवकौ, द्वे महिले, द्वे फले। एतत् सर्वं वयम् अत्र अस्माकं शिबिरेषु अपि वयं पठितवन्तः। 3 छात्राः, 3 नर्तक्यः, 3 पुष्पाणि। अत्र 3 शब्दस्य पुल्लिङ्गरूपं 3, स्त्रीलिङ्गरूपं 3, अनन्तरं नपुंसकलिङ्गरूपं 3 प्रथमाविभक्तिमध्ये। अनन्तरं 4 पत्रकाराः, 4 कूप्यः, 4 छत्राणि। पुनः अत्र चतुर् इति प्रातिपदिकं शब्दः, तस्य पुल्लिङ्गरूपं 4, स्त्रीलिङ्गरूपं 4, नपुंसकलिङ्गरूपं 4 प्रथमाविभक्तिमध्ये। 5 वैद्याः, 5 द्रोण्यः, 5 कङ्कणानि। अत्र यदा वयं 5 इति प्रातिपदिकं प्रविशामः, प्रातिपदिकं पञ्चन्, एकैकस्य एक प्रातिपदिकं भवति। सर्वं पदानि, नामपदानि, अनन्तरं सर्वनामवत् तेषां रूपाणि भवन्ति। अतः पदानि एव, क्रियापदानि न सन्ति किल। यदा पदानि भवन्ति तत्र 7 विभक्तयः भवन्ति एव। अतः प्रथमाविभक्ति, द्वितीयाविभक्ति, तृतीयाविभक्ति, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी सर्वं वयं पश्यामः एव। अस्तु, अनन्तरम् अत्र एक प्रातिपदिकं भवति। प्रातिपदिकम् इति मूलशब्दः। वयं वदामः किल एकः, तस्य प्रातिपदिकम् एक एव। एक एव पुल्लिङ्गे एकः भवति, स्त्रीलिङ्गे एका भवति, नपुंसकलिङ्गे एकं भवति प्रथमाविभक्तिमध्ये। इदानीं प्रथमाविभक्तिमध्ये एव भाषणं करोमि। अनन्तरं वयम् अन्यविभक्तिविषये ज्ञानं प्राप्नुमः, अद्य एव प्राप्नुमः। अनन्तरं द्विप्रातिपदिकं, तदेव पुल्लिङ्गे 2, स्त्रीलिङ्गे 2, नपुंसकलिङ्गे 2 इति रूपं स्वीकरोति। अनन्तरं 3 एक प्रातिपदिकं, पुल्लिङ्गे 3 इति रूपं स्वीकरोति, स्त्रीलिङ्गे 3 इति रूपं स्वीकरोति, नपुंसकलिङ्गे 3 इति रूपं स्वीकरोति। अनन्तरं 4 प्रातिपदिकं, तदेव 4 पुल्लिङ्गे, 4 स्त्रीलिङ्गे, 4 नपुंसकलिङ्गे। यावत् पर्यन्तम् अत्र रूपाणि एकतः 4 पर्यन्तम्, एकतः 4 पर्यन्तं रूपाणि, संख्यारूपाणि भिन्नानि भवन्ति।
एकरूपं पुल्लिङ्गे स्वीकरोति, अन्यरूपं स्त्रीलिङ्गे स्वीकरोति, अन्यरूपं नपुंसकलिङ्गे स्वीकरोति। भिन्नभिन्नरूपाणि भवन्ति। 1 2 3 4 पर्यन्तं। यदा 5 वयं प्रविशामः, 5 प्रातिपदिकात् आरभ्य किं भवति? समानरूपं स्वीकरोति। 5 बालकाः, 5 बालिकाः, 5 वाहनानि। अत्र 5 समानरूपं स्वीकरोति तावदेव। किन्तु अत्र 5 पुल्लिङ्गे अपि 5 अस्ति पदं, स्त्रीलिङ्गे अपि 5 पदम् अस्ति, नपुंसकलिङ्गे अपि 5 पदम् अस्ति। किन्तु स्त्रीलिङ्गपदं पुल्लिङ्गवत् भवति, नपुंसकलिङ्गपदमपि पुल्लिङ्गवत् भवति तावदेव। किन्तु एक पदम् अस्ति। स्त्रीलिङ्गे अपि 5 अस्ति, पुल्लिङ्गे अपि 5 अस्ति, नपुंसकलिङ्गे अपि 5 अस्ति। तादृशमेव 6 6 6 7 7 7 19 पर्यन्तं समानं गच्छति। 19 बालकाः, 19 बालिकाः, 19 वाहनानि, 19 पर्यन्तं गच्छति। इदानीं वयं किम् अवगतवन्तः? संख्याविषये 1 2 3 4 पर्यन्तं पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे रूपाणि भिन्नानि भवन्ति। 5 आरभ्य अग्रे रूपाणि 5 आरभ्य 19 पर्यन्तम् इदानीं वयं स्थापयामः। 5 आरभ्य 19 पर्यन्तं पुल्लिङ्गरूपाणि अपि भवन्ति, स्त्रीलिङ्गरूपाणि अपि भवन्ति, नपुंसकलिङ्गरूपाणि अपि भवन्ति, किन्तु ते समानानि भवन्ति। अतः रूपाणि न इति न वदामः, रूपभेदः नास्ति इति वयं वदामः। तादृशं वयम् अवगच्छामः। अस्तु, इदानीम् अग्रिमपुटे अत्र लिखितमस्ति पठत अवगच्छत च। प्रातिपदिकं पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे। संख्याविषये किञ्चित् अवधानं भवतु। अद्य विषयाः सन्ति अत्र। प्रातिपदिकम् एकः, एका, एकं, द्विप्रातिपदिकम्। अत्र पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे क्रमशः अत्र पदानि दत्तानि। 2 द्वे द्वे, 3 त्रयः, तिस्रः, त्रीणि, 4 प्रथमस्तम्भे प्रातिपदिकं मूलशब्दः, 4 चतस्रः 4, अनन्तरं 5 प्रातिपदिकं 5 5 5, 6 प्रातिपदिकं तदेव 6 भवति अथवा षट् भवति, द्वयमपि शुद्धं। 6 तृतीय जस्त्वमपि भवति, अनन्तरं चत्वमपि भवति। 6 अथवा षट्, षट् षट् षट्, 7 7 7 7, 8 8 8 8, 9 9 9 9, 10 10 10 10, 11 11 11 11, 12 12 12 12, 18 18 18 18, 19 19 19 19। अस्तु, अवधेयम् 1 2 3 4 इत्यादयः संख्यावाचकशब्दाः अपि विशेषणानि भवन्ति। एते 1 2 3 4 विशेषणानि, संख्यावाचकशब्दाः किन्तु ते विशेषणानि। 1 2 3 4 इत्येतेषां चतुर्णामेव त्रिषु लिङ्गेषु रूपाणि भिन्नानि भवन्ति। ततः अग्रे त्रिषु अपि लिङ्गेषु समानं रूपं भवति। वयम् इदानीं दृष्टवन्तः एव। 5 इत्यतः आरभ्य 19 पर्यन्तं संख्यावाचकशब्दाः नित्य बहुवचनान्ताः। पश्यामः चेत् आरम्भे 1, तत्र एकप्रातिपदिकम् एकवचने एव भवति। वयं जानीमः एव, एकप्रातिपदिकं केवलम् एकवचने एव प्रथमाविभक्ति, द्वितीयाविभक्ति, तृतीयाविभक्ति, सप्तमीविभक्तिपर्यन्तं रूपं स्वीकरोति। अनन्तरं द्विप्रातिपदिकं
द्वितीयविभक्ति मध्ये एव रूपं स्वीकरोति। तस्य एकवचनरूपं नास्ति, बहुवचनरूपं नास्ति। कारणं वयम् अवगच्छामः, द्वि इत्युक्ते द्वित्वमेव अथवा द्विवचनमेव अत्र भवितुम् अर्हति। अनन्तरम् अत्र त्रि प्रातिपदिकतारभ्य नित्य बहुवचनम्, अत्र त्रि एकवचनं भवितुं न अर्हति। अतः त्रि आरभ्य सर्वं बहुवचनमेव। अतः एकवचने भवति, द्वि केवलं द्विवचने भवति। अनन्तरं त्रि शब्दातारभ्य 19 पर्यन्तं बहुवचने भवति, 19 पर्यन्तं बहुवचने भवति। तदेव अत्र लिखितमस्ति। अनन्तरम् अष्टं शब्दस्य अष्टौ इति रूपद्वयं भवति। अष्ट बालकाः, अष्टौ बालकाः, द्वयमपि शुद्धं। किन्तु वयम् अस्माकं स्तरे अष्ट इति वदामः चेत् पर्याप्तमेव। अष्टौ इति अत्र श्लोकेषु पदप्रयोगः भवति, अतः ज्ञातव्यमेव। किन्तु आरम्भस्तरे अभ्यासस्तरे एकरूपं वयं शुद्धं जानीमः चेत् सम्यक् भवति। 20तः 99 पर्यन्तं सर्वेपि संख्यावाचकशब्दाः एकवचनान्ताः स्त्रीलिङ्गाः च भवन्ति। इदानीं पश्यतु, वयम् उक्तवन्तः 11, 10, त्रीणि सर्वं बहुवचनम् इति उक्तवन्तः, नित्य बहुवचनम्। इदानीं 19 अपि नित्य बहुवचनं। किन्तु यदा 20 इति वदामः तदा 20 एकवचनं, मतिः शब्दवत्। अनन्तरं स्त्रीलिङ्गपदम्। इदानीं स्त्रीलिङ्गपदम्, अत्र पुल्लिङ्गपदं नास्ति, नपुंसकलिङ्गपदं नास्ति 20 मध्ये। किन्तु 19 मध्ये पुल्लिङ्गपदम् अस्ति। 19 पुल्लिङ्गपदं किं? 19। 19 तस्य स्त्रीलिङ्गपदं किं? 19। 19 तस्य नपुंसकलिङ्गपदं किं? 19। मिलति, रूपाणि मिलन्ति, किन्तु समानानि भवन्ति। तद् सः भिन्नविषयः। किन्तु रूपत्रयम् अस्ति। पुल्लिङ्गरूपम् अस्ति 19, अनन्तरं स्त्रीलिङ्गरूपम् अस्ति, नपुंसकलिङ्गरूपम् अस्ति। किन्तु यदा 20 इति वदामः तदा तत्र पुल्लिङ्गरूपं नास्ति, नपुंसकलिङ्गरूपं नास्ति, बहुवचनं नास्ति, द्विवचनं नास्ति। 20 स्त्रीलिङ्गपदम् एकवचनं। 20 आरभ्य 99 पर्यन्तम् एकवचनान्तम्, अनन्तरं स्त्रीलिङ्गकः। स्पष्टं? 100 नपुंसकलिङ्गे भवति, तदपि एकवचनम्। अस्तु, इदानीं वयं रूपाणि पश्यामः। अहम् उक्तवान् किल नामपदं, किन्तु यद्यपि नामपदम् एतस्य नामानि अथवा विभक्तिरूपाणि सर्वनामवत् भवति। इदानीं वयं यदा पठामः तदा वयम् अवगच्छामः। पठत अवगच्छत च, 260 पुटसङ्ख्या, पेज् 62। एकशब्दः, एकशब्दः इति एकप्रातिपदिकं। पुल्लिङ्गे एकः, एकम्, एकेन, एकस्मै, एकस्मात्, एकस्य, एकस्मिन्। अत्र पश्यतु, एकस्मै रामः भवति चेत् रामाय भवति। अत्र एकस्मै, एकस्मै इत्युक्ते अत्र तद् शब्दवत्। सः, तस्मै, सा, तस्यै तादृशं भवति किल सर्वनामे। अतः अत्रापि एकस्मै, पुल्लिङ्गे एकस्मै, स्त्रीलिङ्गे एकस्यै, सर्वनामवत् रूपम्। अनन्तरम् अत्र सप्तमी मध्ये पश्यामः चेत् रामशब्दस्य रूपं किं? रामे भवति एकवचने सप्तमी। अत्र एकस्मिन् पुल्लिङ्गे, अनन्तरम् अत्र एकस्यां स्त्रीलिङ्गे। अत्र
पुनः तद् शब्द स्त्रीलिङ्गवत् तस्याम्। अस्तु इदानीं समानमेव एकशब्दस्य स्त्रीलिङ्गरूपाणि पश्यामः चेत् एका एकाम् एकया एकस्यै एकस्याः एकस्याः एकस्याम्। नपुंसकलिङ्गे एकशब्दस्य रूपाणि एकम् एकं। नपुंसकलिङ्गे प्रथमाविभक्ति अनन्तरं द्वितीयाविभक्ति रूपद्वयमपि समानं भवति। अतः एकम् एकम्। अनन्तरं पुल्लिङ्गवत् एकेन एकस्मै एकस्मात् एकस्य एकस्मिन्। अस्तु इदानीं द्विशब्दं स्वीकुर्मः। पूर्वं वयं दृष्टवन्तः द्विशब्द नित्य द्विवचने भवति इति। अतः पुल्लिङ्गे द्वौ द्वौ कारणं किं द्विवचने प्रथमाविभक्ति द्वितीयाविभक्ति समानरूपं स्वीकरोति, तृतीया चतुर्थी पञ्चमी समानरूपं स्वीकरोति, अनन्तरं षष्ठी सप्तमी समानरूपं स्वीकरोति। तदेव अत्र वयं पश्यामः। पुल्लिङ्गे द्वौ द्वौ द्वाभ्यां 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 द्वयोः द्वयोः। स्त्रीलिङ्गे किं भवति द्वे द्वे द्वे। तदनन्तरं द्वाभ्यां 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 पुल्लिङ्गवत् द्वयोः द्वयोः पुनः पुल्लिङ्गवत्। अनन्तरं नपुंसकलिङ्गे द्वे एव द्वे द्वे फले द्वे बालिके द्वे एव समानं भवति। द्वितीयाविभक्ति मध्ये द्वे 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 द्वाभ्यां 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 द्वयोः द्वयोः। बहु सुलभम्। अधिक नपुंसकलिङ्गरूपाणि स्त्रीलिङ्गवत् भवति पूर्णतया। अनन्तरं पुनः स्त्रीलिङ्गरूपाणि अपि तृतीयाविभक्ति आरभ्य पुल्लिङ्गवत् भवति। कारणं द्वितीयाविभक्ति मध्ये तादृशम् अस्ति। यदा वयम् अत्र परिशीलनं कुर्मः चेत् वयम् अवगच्छामः। अस्तु इदानीं त्रिशब्दः पुनः पुल्लिङ्गे। इदानीम् एतत् अत्र पश्यतु एक एकं सर्व एकशब्दस्य एकवचनान्तमेव भवति। अनन्तरं द्विशब्दस्य द्विवचनरूपमेव भवति। इदानीम् अत्र त्रिशब्दं वयं यदा पश्यामः चेत् अत्र बहुवचनरूपं दृश्यते। त्रयः त्रीन्, तत्र बालकान् तादृशं त्रीन्, त्रयः त्रीन् त्रिभिः त्रिभ्यः त्रिभ्यः त्रयाणां त्रिषु वृक्षेषु पुल्लिङ्गरूपाणि एव। अत्र एकवचनरूपं न दृश्यते, द्विवचनरूपं न दृश्यते। सर्वसप्तरूपाणि बहुवचनरूपाणि एव। कारणं त्रि एक बहुवचन नित्य बहुवचनमेव। अनन्तरं स्त्रीलिङ्गे तिस्रः तिस्रः तिसृभिः तिसृभ्यः तिसृभ्यः तिसृणां तिसृषु। नपुंसकलिङ्गे त्रीणि त्रीणि अन्य सर्वं पुल्लिङ्गवत् त्रिभिः त्रिभ्यः त्रिभ्यः त्रयाणां त्रिषु। अनन्तरम् इदानीं चतुर्शब्दः पुल्लिङ्गे पुनः एतद् बहुवचनरूपमेव भवति, नित्यबहुवचनं। चत्वारः चतुरः द्वितीयविभक्ति मध्ये प्रथमविभक्ति मध्ये चत्वारः चत्वारः बालकाः गच्छन्ति। अनन्तरं चतुरः गुरुः चतुरः बालकान् आह्वयति। अत्र किञ्चित् जागरूकतया वक्तव्यं। गुरुः चतुरः शिष्यान् आह्वयति। द्वितीयविभक्ति मध्ये चतुरः भवति। अनन्तरं चतुर्भिः तृतीयविभक्ति चतुर्भ्यः चतुर्भ्यः चतुर्णां चतुर्षु। स्त्रीलिङ्गे चतस्रः चतस्रः चतस्रभिः चतस्रभ्यः चतस्रभ्यः चतस्ॄणां
चतस्रुषु अनन्तरं नपुंसकलिङ्गे चत्वारि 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 फलानि सन्ति अनन्तरं चत्वारि फलानि आनयतु अस्तु अनन्तरं शेषः पुल्लिङ्गवत् चतुर्भिः चतुर्भ्यः चतुर्भ्यः चतुर्णां चतुर्षु नपुंसकलिङ्गे अनन्तरं पञ्च इदानीं पञ्चन् प्रातिपदिकं यदा सामान्यतया नकारान्त प्रातिपदिकं भवति चेत् किं भवति अन्तिमविद्यमान नकारः लोपः भवति तदेव अत्र वयं द्रष्टुं शक्नुमः पञ्च पञ्च पुल्लिङ्गे अपि पश्यतु पुल्लिङ्गे प्रथमाविभक्ति द्वितीयाविभक्ति द्वयोः मध्ये भेदः न भवति पञ्च पञ्च पञ्चबालकाः तिष्ठन्ति अहं पञ्चबालकान् आह्वयामि पञ्च समानं भवति अनन्तरं पञ्चभिः पञ्चभ्यः पञ्चभ्यः पञ्चानां पञ्चसु सकारः एव कारणं पूर्वम् अकारः अस्ति इति कारणात् अत्र षकारः न भवति सकारः एव पञ्चसु पञ्चसु पुनः एकवारं पठामि पञ्च पञ्च पञ्चभिः पञ्चभ्यः पञ्चभ्यः पञ्चानां पञ्चसु समानरूपं स्त्रीलिङ्गे समानरूपं नपुंसकलिङ्गे भवति तादृशमेव 19 पर्यन्तं यत्र पुल्लिङ्गं पुल्लिङ्गवत् इति लिखितमस्ति तत्र पुल्लिङ्गरूपाणि दृष्ट्वा रिक्तस्थानानि पूरयत अस्तु इदानीम् अभ्यासः कश्चन गीताशिबिरे भागं गृहीतवान् तेन तस्य जीवने परिवर्तनं भवति ततः स कं निर्णयं करोति इति अत्र लिखितमस्ति तत्र एकशब्दस्य उचितरूपाणां साहाय्येन रिक्तस्थानानि पूरयत एकशब्दस्य प्रथमाविभक्तितः सप्तमीविभक्तिपर्यन्तं रूपाणि दत्तानि वयं जानीमः एकशब्दः तस्य एकवचनरूपाणि एव भवन्ति अतः अत्र पश्यतु एकः एकम् अनन्तरम् एकेन एकस्मै एकस्मात् एकस्य एकस्मिन् सप्त विभक्तिरूपाणि अत्र दत्तानि वयं पूरयामः अत्र एकः लेखः अस्ति वयं लेखं पठित्वा पूरयामः प्रतिदिनं गीतायाः डैश् अध्यायं पठामि कोऽपि वदति तत्र किं पदम् उचितम् उत्तमम् एकम् अध्यायं पठामि डैश् श्लोकस्य कण्ठपाठं करोमि एकस्य श्लोकस्य कण्ठपाठं करोमि प्रतिमासं डैश् जनाय गीता पुस्तकं ददामि एकस्मै पुनः वदतु एकस्मै एकस्मै शुद्धम् एकस्मै एव अत्र जनाय नामपदं जनाय रामाय कृष्णाय इति भवति किन्तु यदा सर्वनामवत् रूपाणि भवन्ति चेत् तत्र एकस्मै रूपं डैश् जनेन सह वा गीताविषये चर्चां करोमि एकेन जनेन सह वा उत्तमं गीता जयन्त्याः डैश् दिनात् पूर्वं सर्वत्र गीता सन्देशं प्रसारयामि एकस्मात् उत्तमं वर्षे डैश् सप्ताहे गीता शिक्षणे भागं वहामि एकस्मिन् सप्ताहे सप्ताहे नामपदं सप्तमी एकवचनम् एकस्मिन् अपि सप्तमी एकवचनम् अत्र भेदः अस्ति समानरीत्या रूपं न भवति कारणं सर्वनामवत् अत्र रूपस्वीकरणं भवति किन्तु नामपदे भिन्नरीत्या रूपस्वीकरणं भवति अनन्तरम् अहं डैश् एव चेदपि गीता कक्ष्यां सञ्चालयामि अहम् एक एव चेदपि गीता कक्ष्यां
सञ्चालयामि। अग्रिम अभ्यासः तत्र भवन्तः केवलं शृण्वन्तु पर्याप्तम्। एतद् भगवद्गीतातः चित्वा अत्र पूरणीयम्। इदानीं समयः नास्ति, भवन्तः गृहे कर्तुं शक्नुवन्ति। अत्र गीता श्लोकसङ्ख्या अपि दत्ता अस्ति, अतः वदामि। आवरणे विद्यमानं तत्तत् संख्याकं गीताश्लोकम् अवलोक्य संख्यावाचकशब्दानाम् उचितरूपैः यथोदाहरणं रिक्तस्थानं पूरयत। हे सहस्रबाहो, त्वं पुनः चतुर्भिः भुजैः युतं रूपं स्वीकुरु। अर्जुनः वदति, विश्वरूपदर्शनं दर्शितवान्, अर्जुनः भीतः जातः, सः वदति यथा पूर्वम् आसीत् तथा गच्छतु, चतुर्भिः भुजैः युक्तं रूपं स्वीकुरु। अनन्तरं दाशि कार्याणि मनीषिणां पावनानि। अत्र त्रीणि कार्याणि मनीषिणां इति मनुष्याणां पावनानि। पावनानि इत्युक्ते शुद्धीकरणानि। पावकः अग्निः शुद्धं करोति, अतः पौ धातुतः पावनानि। यज्ञः तानि कानि? यज्ञः दानं तपः, त्रीणि कार्याणि। यज्ञः दानं तपः, एतत् सर्वम् अत्र न अपेक्षितम्। इदानीम् अत्र श्लोकं स्वीकरोति चेत् 18 अध्याये 5मः श्लोकं, तत्र त्रीणि पदमस्ति, तदेव अत्र स्थापनीयं। तस्मात् उद्धृतमस्ति। डाशि कर्मचोदनाः भवन्ति। कर्मचोदनाः भवन्ति। चोदना इत्युक्ते प्रेरणा, चोदयति। तिस्रः कर्म, तिस्रः के इत्युक्ते ज्ञानं ज्ञेयं परिज्ञाता इति तिस्रः किं वदति? चोदनाः, कर्मचोदनाः। ज्ञानमेव, ज्ञानतो विषयः ज्ञानं। ज्ञेयं अनन्तरं ज्ञाता। ज्ञेयम् इत्युक्ते ज्ञानयोग्यं विषयः। ज्ञानम् एकम्, अनन्तरं ज्ञेयम् इति योग्यं ज्ञानार्थं। सर्वं ज्ञानार्थं योग्यं वा न भवति किल। ज्ञायम् इत्युक्ते ज्ञानयोग्यं विषयः। अनन्तरं ज्ञाता। त्रयं सम्यक् ज्ञानविषयः, अनन्तरं तस्य योग्यता, अनन्तरं ज्ञाता। सर्वं सम्यक् कार्यं करोति चेत् अत्र चोदिता भवति, अग्रे अग्रे कार्यं गच्छति। अनन्तरं तिसृभिः श्रद्धाभिः उपेत एव मनुष्यः। श्रद्धा स्त्रीलिङ्गपदम् इति कारणात् तिसृभिः श्रद्धा। श्रद्धा इत्युक्ते अवस्था, सात्वकी, अनन्तरं राजसी, तामसी व्यवस्था। तिसृभिः श्रद्धाभिः उपेत एव मनुष्यः। उपेत इत्युक्ते सहितः, युक्तः मनुष्यः। अस्माकं तु सर्वेषां गुणत्रयम् अस्ति। सात्विकगुणं, राजसिकगुणं, तामसिकगुणम् अस्ति। तदेव अत्र भगवान् कृष्णः उक्तवान्। अस्मिन् लोके आसुरः दैवः इति द्वौ भूतसर्गौ स्तः। भूतसर्गौ इत्युक्ते मनुष्यसृष्टि, द्विवचनं सर्गौ। भूतसर्गः, भूतसर्गौ। अनन्तरं मनुष्यसृष्टिः, मनुष्यसृष्टि, द्वौ। अनन्तरं कामः, क्रोधः, लोभः इत्येतानि त्रीणि नरकस्य द्वाराणि। ये नरकं गन्तुम् इच्छन्ति ते एतद् आश्रयं कुर्वन्ति, काम, क्रोध, लोभ। अनन्तरम् असुरगुणसम्पन्नाः अहङ्कारः, बलं, दर्पः, कामः, क्रोधः इति पञ्चभिः दोषैः। अत्र पञ्च अस्ति किल। अहङ्कारः, बलं, दर्पः, कामः, क्रोधः इति पञ्चभिः दोषैः माम् आत्मपरदेहेषु प्रद्विषन्ति। भगवान् श्रीकृष्णः किं वदति इत्युक्ते अहम् अन्तर्यामि, अहमेव अत्र भवामि किल। एकैकस्य मनुष्यस्य हृदये भवन्तः ईदृशगुणान् प्रकटीकृत्य
मां दूषयन्ति अन्तर्याम्या अहमस्मि आत्मपरदेहेषु आत्मा अन्यदे इदानीम् आत्मा तु अस्ति एव नित्यः किन्तु अस्माकं शरीरे तिष्ठति अतः परदेहेषु विद्यमान अन्तर्यामी दुःखितः भवति इति भगवान् श्रीकृष्णः वदति यदा अस्माकं कोपः क्रोधः लोभः ईदृश नीच विषयः मनसि उत्पन्नः भवति चेत् अस्माकं हृदये विद्यमान अन्तर्यामी ईश्वरः दुःखितः भवति अत्र खेदयति प्रदिशन्ति खेदयन्ति दुःखम् अनुभवति एषः लोकः क्षरः अक्षरः इति द्वाभ्यां पुरुषाभ्यां युतः अस्ति लोकः अत्र नित्यः अपि अस्ति अनन्तरम् अनित्यः वा वदामः किल अविनाशी अनन्तरं विनाशी विनाशी तो सर्वम् अविनाशी अत्र आत्मा यः चालयति ईश्वरः तो अविनाशी अतः लोके क्षरः विनाशी अक्षरः अविनाशी इति द्वाभ्यां पुरुषाभ्यां युतः अस्ति अनन्तरं त्रयः गुणाः भवन्ति सत्वं रजः तमः इति त्रयः अत्र अस्मिन् लोके कर्मयोगः ज्ञानयोगः च इति द्वे निष्ठे स्तः कर्मयोगः ज्ञानयोगः निष्ठा निष्ठे निष्ठा इत्युक्ते व्यवस्था व्यवस्थे तादृशस्थितिः अनन्तरम् अप्रकाशः अप्रवृत्तिः प्रमादः मोहः च इति चत्वारि तामसलक्षणानि सर्वं भगवद्गीतायां भगवान् श्रीकृष्णः वदति तामसलक्षणानि वदति बुद्धिरहितः अविवेकः अनन्तरम् अप्रवृत्तिः किमपि कार्यं न करोति प्रवृत्तिः एव नास्ति तस्य अनन्तरं प्रमादः इत्युक्ते अनवधानम् अवधानं न भवति सर्वदा किमपि किमपि करोति अनन्तरं मोहः मोहः पुनः मन्दत्वं च इति चत्वारि तामसलक्षणानि प्रमादः इत्युक्ते इण्डिफरेण्ट् इण्डिफरेण्ट् श्रद्धा नास्ति अवधानं नास्ति इति कारणात् पञ्चभिः इन्द्रियैः कायः मनः बुद्धिः इति पञ्चभिः इन्द्रियैः पञ्च इन्द्रियाणि सन्ति किल पञ्च कर्मेन्द्रियाणि पञ्च ज्ञानेन्द्रियाणि अतः पञ्चभिः इन्द्रियैः कायः मनः बुद्धिः इति त्रिभिः साधनैश्च योगिनः आत्मशुद्धये कर्म कुर्वन्ति एतत् सर्वम् अत्यन्तं सुलभं भवन्तः भगवद्गीतां पुस्तकम् उद्घाटयन्तु अत्र श्लोकसङ्ख्या दत्ता अस्ति अनन्तरं तत्र पश्यति चेत् फिल इन द ब्लैंक तावदेव इन्द्रियार्थे द्वौ रागद्वेषौ व्यवस्थितौ इन्द्रियार्थे इन्द्रियार्थे इत्युक्ते इन्द्रियविषये ज्ञानेन्द्रिय भवतु कर्मेन्द्रिय भवतु अत्र रागः इच्छा अनन्तरं द्वेषः तद् भवति एव इति भगवान् श्रीकृष्णः वदति अस्माभिः प्रयत्नेन अत्र एतस्य नियन्त्रणं करणीयम् इन्द्रियाणि भवन्ति चेत् तत्र निश्चयेन रागः भवति केन कारणेन अत्र सुगन्धपुष्पं भवति चेत् इच्छा भवति एव अनन्तरं मिष्टान्नं मिलति चेत् रसगन्ध सर्वं कार्यं करोति एसि भवति चेत् त्वक् सुखम् अनुभवति इच्छति रागः भवति अनन्तरं द्वेषः अपि भवति यत् अस्माकं इच्छा नास्ति तद् पश्यामः चेत् द्वेषः भवति सर्वम् अस्ति एव अस्तु विशेष्यम् अनुसृत्य विशेषणस्य संख्यावाचकशब्दस्य उचितेन रूपेण रिक्तस्थानं पूरयत अत्रापि सर्वं प्रथमाविभक्तिमध्ये एव सामान्यतया प्रथमाविभक्ति एकमेव द्वितीयाविभक्तिमध्ये अस्ति केवलम् एकं पश्यामः एका गायिका अत्र संख्या दत्ता अस्ति तस्य रूपं वक्तव्यं तावदेव एका गायिका गायति अनन्तरं टु अहम् आङ्ग्लभाषायां वदामि अथवा द्वे पुस्तके स्तः तदेव भवति द्वे पुस्तके स्तः
अनन्तरं कमलानि सन्ति अत्र पश्यतु पञ्चम कोऽपि वदति वा पञ्चकमलानि सन्ति पञ्चकमलानि अनन्तरं धेनवः चरन्ति तिस्रः धेनवः चरन्ति अहं प्रथमस्तम्भे अस्मि अनन्तरं लेखन्यौ स्तः द्वे लेखन्यौ स्तः केन कारणेन द्वे स्त्रीलिङ्गपदम् इति कारणात् अस्तु ताः डाश् कन्दुकानि क्रीणन्ति त्रीणि कन्दुकानि क्रीणन्ति अनन्तरं पञ्च पञ्चफलानि चिनोति अग्रिम वदति वा कोऽपि चे शतस्रः उत्पीठिकाः स्थापयन्ति अत्र द्वितीयविभक्तिमध्ये अस्ति वर्णकाराः सप्तवर्णान् लेपयन्ति उत्तमम् अनन्तरं वानराः क्रीडन्ति अग्रिमस्तम्भः षड् त्रयः न त्रयः एव अत्र तु त्रयः वानराः क्रीडन्ति अनन्तरं सेवकाः सन्ति पञ्चसेवकाः उत्तमं पुष्पं पतति एकं अस्तु सुलभमेव अनन्तरं युवकौ क्रीडतः चतुर्दश द्वौ युवकौ पुल्लिङ्गपदं द्वौ युवकौ क्रीडतः अनन्तरम् आसन्दाः सन्ति अष्ट आसन्दाः सन्ति उत्तमम् अग्रे गच्छामः अग्रिमः चतुर्थ कोष्टके विद्यमानानि पदानि चित्वा रिक्तस्थानेषु योजयेत अत्र सप्तविभक्तः तेषां रूपाणि सन्ति अतः जागरूकतया अत्र पूरणीयः विषयः अद्य मम गृहं प्रति त्रयः अतिथयः आगताः तस्मिन् ग्रामे डाश् संस्कृतगृहाणि सन्ति चत्वारि उत्तमं भवान् डाश् हस्ताभ्यां मा खादतु द्वाभ्यां हस्ताभ्यां बहु उत्तमम् अनन्तरं डाश् लतायाम् एव पुष्पाणि सन्ति एकस्याम् उत्तमम् एकस्यां लतायाम् एव पुष्पाणि सन्ति नर्तकीनां नृत्यं पश्य तिसृणां नर्तकीनां नृत्यं पश्य अत्र पश्यतु एतद् षष्ठी बहुवचनरूपं तिसॄणां पूर्वम् आसीत् किल एकस्यां लतायाम् एकस्यां सप्तमी एकवचनरूपम् अनन्तरं डाश् काव्यानां लेखनेन सः विख्यातः पञ्चानां काव्यानाम् उत्तमं सः राजा डाश् वीरैः सह युद्धं कृतवान् दशभिः अत्र तृतीया विभक्ति बहुवचनं दशभिः वीरैः सह युद्धं कृतवान् उत्तमं डाश् ग्रामेभ्यः जनाः आगतवन्तः षड्भ्यः ग्रामेभ्यः जनाः आगतवन्तः अत्र पञ्चमी बहुवचनं रूपं षड्भ्यः पञ्चमी बहुवचनरूपं डाश् बालिकाभ्यः पारितोषिकं दत्तवान् चतुर्भ्यः चतुर् तस्य स्त्रीलिङ्ग चतुर्थीविभक्तिरूपं बहुवचनं चतस्रभ्यः बालिकाभ्यः पारितोषिकं दत्तवान् चतुर्थीविभक्ति बहुवचनरूपम् अनन्तरं भारतस्य यशः डाश् दिक्षु व्याप्तमस्ति भारतस्य यशः चतस्रिषु दिक्षु व्याप्तमस्ति केन कारणेन दिक्षु सप्तमी अतः अत्र चतस्रिषु सा आपणतः डाश् लेखनीः क्रीणाति अत्र तिस्रः द्वितीयविभक्ति बहुवचनरूपं तिस्रः प्रथमाविभक्तिमध्येपि तिस्रः एव अनन्तरं द्वितीयविभक्तिमध्येपि तिस्रः द्वयमपि बहुवचने स्तः अस्तु
आवरणे विद्यमान संख्यानुगुणं रिक्तस्थानं पूरयेत। बहु सुलभमेव। एकस्मिन् ग्रामे महोदय सन्देहमस्ति वदतु। दिक्षुः इत्युक्ते किं? दिक्षु इत्युक्ते किं? दिशा दिशा एव दिक् भवति किल। अस्तु अस्तु दिक् एव दिशा भवति। दिक्षु दिक् दिक् बालकः सर्वं वदामः किल। चतुर्भवति। अस्तु अस्तु। आवरणे विद्यमान संख्यानुगुणं रिक्तस्थानं पूरयते। एकस्मिन् ग्रामे शीघ्रं पठामः वा? कोऽपि वदति? चत्वारः युवकाः आसन्। ते चत्वारः अपि विविध शास्त्राणि जानन्ति स्म। तेषु चतुर्षु युवकेषु एकं युवकं विहाय अन्ये त्रयः युवकाः मूर्खाः आसन्। बहु उत्तमं। कदाचित् ते एकेन वनमार्गेण गच्छन्ति स्म। तदा एकस्य वृक्षस्य अधः एकस्य सिंहस्य मृतशरीरं दृष्टवन्तः। मृतं सिंहं दृष्ट्वा चतुर्षु युवकेषु एकः युवकः उक्तवान्, मित्राणि, अस्माकं शास्त्रज्ञानस्य परीक्षणार्थम् उत्तमः अवसरः प्राप्तः। वयं मन्त्रशक्तिप्रयोगेन एनं मृतं सिंहं सजीवं कारयामः इति। तत् श्रुत्वा द्वौ युवकौ तस्य वचनम् अङ्गीकृतवन्तौ। परन्तु बुद्धिमान् युवकः तेषां निर्णयं न अङ्गीकृतवान्। सः तान् त्रीन् अपि सुहृदः उक्तवान्। सुहृदः इत्युक्ते मित्रं, पुल्लिङ्गपदम्। उक्तवान्, भोः कृपया एनं सिंहं मा जीवयन्तु। यदा सः प्राणान् धारयति तदा अस्मान् चतुरः अपि मारयति। अतः एतम् उद्यमं परित्यजन्तु, एतत् कार्यं प्रयत्नं परित्यजन्तु इति। परन्तु त्रयः अपि मूर्खाः तस्य वचनं न श्रुतवन्तः। ते सिंहं जीवयितुम् आरभन्त। तदा बुद्धिमान् युवकः समीपस्थं एकं वृक्षम् आरुह्य उपविष्टवान्। ततः तेषां त्रयाणां युवकानां मन्त्रप्रयोगेण सिंहः प्राणान् अदरत्। नितरां बुभुक्षितः सः झटिति एव तान् त्रीन् अपि युवकान् अमारयत्। कोष्टके कानिचन पदानि सन्ति। तेषु भवतां गृहे कानि कति सन्ति इति लिखत। भवन्तः गृहे लिखन्तु। उदाहरणार्थं वदामि, अत्रापि दत्तमस्ति। मम गृहे 16 आसन्दाः सन्ति। अनन्तरं मम गृहे 3 भगिन्यः सन्ति। अनन्तरं मम गृहे 3 प्रकोष्ठाः सन्ति। तादृशं सर्वं 5 उपरि न स्वीकुर्वन्तु। 1 2 3 4 सर्वं कुर्वन्तु। अनन्तरं द्वाराणि, मम गृहे 18 द्वाराणि सन्ति, अथवा मम गृहे 3 द्वाराणि सन्ति इति। तादृशं भवन्तः अभ्यासं कुर्वन्तु। केन कारणेन अजाः 5 अपि वक्तुं शक्नोति। अनन्तरम् अत्र मम गृहे 4 अजाः सन्ति। अजः स्वीकरोति चेत् 4, अजा स्वीकरोति चेत् मम गृहे 4 अजाः सन्ति। तादृशं भिन्नभिन्नरीत्या भवन्तः कृपया अभ्यासं कुर्वन्तु। केवलं मम गृहे 5 अजाः सन्ति, मम गृहे 6 अजाः सन्ति, मम गृहे 7 अजाः सन्ति इति वयं वदामः चेत् अस्माकम् अभ्यासः न भवति। कारणं तत् समानं भवति।
पञ्च आरभ्य 18 पर्यन्तं समानं गच्छति अथवा 20 अपि 21 अथवा 25 50 मम गृहे 50 धेनवः सन्ति तादृशमपि वयं वक्तुं शक्नुमः सर्वं वदतु अभ्यासः भवतु पुनः पुनः वदामः चेदेव अभ्यासः भवति अस्तु अग्रे गच्छामः संख्यावाचक शब्द सहितानि एतानि सुभाषितानि पठत अवगच्छत च सुलभानि सुभाषितानि एव अहं पठामि एक एव खगो मानि वने वसति चातकः पिपासितो वा म्रियते याचते वा पुरन्दरम् एक पक्षी वास्तविकरीत्या पक्षी अस्ति वा अहं न जाने अत्र चातकः इति एकः पक्षी अस्ति पक्षी तु पुल्लिङ्गपदं चातकः पक्षी अस्ति सः किं करोति अत्र तडागे विद्यमान अथवा नद्यां विद्यमान जलं न पिबति यदा वृष्टिः भवति तस्मात् एव सः जलं पिबति यदा पिपासा भवति चेत् इन्द्रं प्रार्थयति इदानीं वृष्टिः भवतु तदनन्तरं वृष्टिजलं पिबति वृष्टिजलं न मिलति चेत् मरणं प्राप्नोति वने वसत्सु पक्षिषु चातकपक्षी अत्यन्तं स्वाभिमानी सः जलार्थं भगवन्तम् इन्द्रमेव याचते न तु अन्यं कमपि पिपासया मरणावस्था समयेपि मरणावस्थामेव प्राप्नुयात् चेदपि सः इन्द्रात् अन्यं न याचते मरण सन्दर्भे अपि सः समीपे विद्यमान घटजलं न पिबति अस्तु विद्या शस्त्रं च शास्त्रं च द्वे विद्ये प्रतिपत्तये आद्याहास्याय वृद्धत्वे द्वितीयाद्रियते सदा अत्र कः विषयः शस्त्र यदस्ति विद्या अनन्तरं शास्त्रविद्या अस्ति अस्माकम् इच्छानुसारं वयं स्वीकर्तुं शक्नुमः शस्त्रविद्यां पठति चेत् वार्तिके यदा वृद्धः भवति तदा किमपि प्रयोजनं नास्ति तदा सः किमपि स्वीकृत्य किमपि करोति चेत् हास्याय भवति किन्तु शास्त्रं पठति चेत् यदा वृद्धः भवति तदापि तस्य आदरः अस्ति इति अत्र सुभाषितकारः वदति यत् किमपि कार्यं साधयितुं शस्त्रं शास्त्रं चेति विद्याद्वयं वर्तते प्रथमा शस्त्रविद्या वार्धक्ये हास्यास्पदं भवति परं द्वितीया शास्त्रविद्या सदा एव गौरवास्पदं भवति गौरवविषयः भवति एव पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञां विधीयते मूढैः पाषाणखण्डेषु रत्नसंज्ञां विधीयते अत्र वास्तविकरीत्या सुभाषितकारः वदति पृथ्व्यां जलम् अन्नं सुभाषितमेव रत्नत्रयं किन्तु मूढाः वज्रम् अनन्तरम् अन्ये सर्वं पाषाणखण्डः भवति किल सर्वं पाषाण एव तेषामेव रत्नम् इति वदन्ति इति वदति ये सर्वे मूढजनाः इति वदति जगति भूमौ जलम् अन्नं सुभाषितं च इति त्रीणि रत्नानि सन्ति किन्तु मूढाः जनाः पाषाणखण्डान् पाषाण इति शिलाखण्डान् पाषाणखण्डान् एव रत्नानि मन्यन्ते वज्रमपि एकः पाषाणखण्डः एव अनन्तरम् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम् एकः बालकः युवकः कोऽपि सः सर्वदा सेवां करोति केषां सेवां करोति अभिवादनं कृते सेवां करोति नित्यं वृद्धानां वृद्धः इत्युक्ते वयोवृद्धः अथवा ज्ञानवृद्धः कोऽपि भवतु तेषां तस्य चत्वारि वर्धन्ते किम् एषः बलम् अनन्तरम् आयुः विद्या तेषां वर्धनं भवति तेन कारणेन तस्य सत्कार्यबलात् इति वदति ज्येष्ठानां महोदय विधीयते इत्युक्ते किं कुत्र विधीयते इत्युक्ते एतदेव रत्नम् इति वदन्ति किल तदेव विधि
इदानीं एक सुभाषितं भवान् वैरम् इति स्वीकरोति वा? न स्वीकरोति। एक साक्षात् एक कार्बन् एव वैरं तद् भवान् विधीयते विधि एव इट् इस् मैंडेट तादृश अर्थे भवति तदेव अङ्गीकुर्वन्ति इति अर्थे भवति। धन्यवादः। अनन्तरम् ज्येष्ठानाम् अभिवादनस्य स्वभावः यस्य अस्ति यः वयोवृद्धानां ज्ञानवृद्धानां च सेवनं करोति तस्य आयुः विद्या यशः बलं च इति एतानि चत्वारि वर्तन्ते। उत्तममेव। आचार्य प्रतिपत्तये इत्युक्ते कुत्र अस्ति? तत्र विद्या शास्त्रं च द्वे विद्ये प्रतिपत्तये। प्रतिपत्तये द्वे विद्ये स्तः इति अर्थे भवति। अस्तु अस्तु धन्यवादः। विद्या शस्त्रविद्या अनन्तरं शास्त्रविद्या इति विद्याद्वयं वर्तते। अस्तु अस्तु आचार्य। अनन्तरं पञ्चभिः सह गन्तव्यं स्थातव्यं पञ्चभिः सह पंचभिः सह वक्तव्यं न दुःखं पञ्चभिः सह। अत्र पञ्चभिः इत्युक्ते संख्या न, यद्यपि संख्या दत्तमस्ति बहुभिः इति अर्थे। अत्र सुभाषितकारः पञ्च गणनां कृत्वा न पञ्चभिः इत्युक्ते बहुभिः सह गन्तव्यं। यत्र कुत्रापि गच्छति चेत् मिलित्वा गच्छतु। सङ्घटनस्य विषयं वदति सः। बहुभिः सह सङ्घटनरीत्या वासं करोतु, मिलित्वा वासं कुर्वन्तु, अनन्तरं मिलित्वा भाषणं करोतु, मिलित्वा पठनं करोतु। तादृशं यः मिलित्वा जीवनं करोति तस्य दुःखं न भवति इति सुभाषितकारः वदति। बुद्धिमता जनेन पञ्चभिः जनैः सह गमनं, पञ्चभिः इत्युक्ते बहुभिः जनैः सह गमनं करणीयं। पञ्चभिः बहुभिः जनैः सह स्थातव्यं वक्तव्यं च। एवं पञ्चभिः बहुभिः सह जीवनेन कदापि दुःखं न सम्भवति। अस्तु। उद्यमः साहसं धैर्यं बुद्धिः शक्तिः पराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्। अत्र उद्यमः इत्युक्ते प्रयत्नः, उद्यमः साहसम् इत्युक्ते एंटरप्राइज हिम्मत् अथवा उग्रशूरत्वं सर्वं साहसं धैर्यं बुद्धिः शक्तिः पराक्रमः षड् एते यत्र वर्तन्ते तत्र ईश्वरस्य साहाय्यं मिलति। परिश्रमः साहसं धैर्यं बुद्धिः शक्तिः पराक्रमः इत्येते षड् गुणाः यत्र सन्ति तत्र ईश्वरः साहाय्यं करोति। उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणमो अष्टांग उच्यते। अष्टांग नमस्कारः। अत्र अष्टांगानाम् अत्र विवरणं दत्तमस्ति। उरसा उरस् वक्षस्थलं, शिरसा दृष्ट्या मनसा वचसा पद्भ्यां कराभ्यां कर्णाभ्यां नमामः। तदेव साष्टांग नमस्कारः इति वदामः। वक्षस्थलेन मस्तकेन दृष्ट्या मनसा वाचा पादाभ्यां हस्ताभ्यां कर्णाभ्यां च क्रियमाणः नमस्कारः साष्टांग नमस्कारः इति कथ्यते। अनन्तरम् अत्र भगवद्गीतातः श्लोकाः उद्धृताः। अत्र एकैकश्लोकमध्ये अत्र संख्यावाचकं पदमस्ति। भवन्तः गृहे पठन्तु। एकम् अस्ति अत्र प्रथममध्ये 5.5 मध्ये एकं साङ्ख्यं द्वौ भूतसर्गौ त्रिभिः गुण सर्वम् अत्र समयः नास्ति। तद् केवलम् अत्र श्लोकेषु अपि संख्यावाचकपदानि सन्ति इति दर्शनार्थम् अत्र मुद्रितमस्ति। सूक्तिः मनः एव मनुष्याणां कारणं बन्धमोक्षयोः। मनुष्याणां बन्धमोक्षयोः कारणं मनः एव। मनः कारणात् एव अत्र संसारबन्धने सः तिष्ठति अथवा सः
सः मोक्षं प्राप्नोति इत्युक्ते मोक्षं प्राप्नोति इत्युक्ते तस्मात् बहिः आगच्छति, सः सुखम् अनुभवति। नो चेत् अत्र एव मम पुत्रः, मम गृहं, मम लेखनी, मम लेखनी अत्र नष्टं भवति चेत् कति दिनानि दुःखं भवति। सर्वं मनुष्याणां मनः एव, मनः तत्र अस्ति, मनः एव मनुष्याणां बन्धस्य कारणम् अनन्तरं मोक्षस्य कारणम् इति अत्र वदति। इदानीं वयं किं कुर्मः, एकं प्रदर्शयामि। अत्र अधिकविषयाः सन्ति, एक रैटप् अहम् इदानीं तद् वयं पश्यामः, पठामः अपि एतस्मिन् विषये एव, संख्याविषये। संख्यासु लिङ्गभेदः, लिङ्गभेदः अस्ति। संख्या वयं दृष्टवन्तः, संख्यावाचकशब्दाः विशेषणानि अत्र लिखितमस्ति। संख्यावाचकशब्दाः विशेषणानि, तत्र किमपि संशयः नास्ति। संख्यावाचकशब्दानां लिङ्गभेदः अपि अस्ति। इदानीम् 1 2 3 4 इत्येतेषां चतुर्णाम् एव त्रिषु लिङ्गेषु रूपाणि भिन्नानि वयं दृष्टवन्तः। 1 2 3 4 तत्र पुल्लिङ्गे एकरूपम् अस्ति, स्त्रीलिङ्गे एकरूपम् अस्ति, नपुंसकलिङ्गे एकभिन्नरूपम् अस्ति, एकैकरूपं भिन्नं भवति सामान्यतया। 5तः 19 पर्यन्तं त्रिषु लिङ्गेषु रूपाणि समानानि। अहम् अत्र पुनः पुनः अत्र पुस्तके अपि दत्तमस्ति, अहमपि अत्र लिखितवान् अस्ति 19 इति एकः विषयः अस्ति। संख्या 1तः 19 पर्यन्तम् एकः गणः इति चिन्तयतु, 20 आरभ्य अग्रे सर्वम् अन्य एकः गणः इति चिन्तयन्तु। विषयः अस्ति, इदानीं वयं पश्यामः केन कारणेन इति। आचार्य, तत्र इत्येतेषां लिखितमस्ति, इत्येषां भवति वा इत्येतेषां भवति वा? इति एतेषां। धन्यवादः। अनन्तरं 5तः 19 पर्यन्तम् अहम् उक्तवान् एव। अस्तु, इदानीं पश्यामः चेत् समान अत्र किमर्थम् ईदृशं लिखितवान्? 5 एक नीलवर्णे भवति चेत् पुल्लिङ्गे, अनन्तरं पाटलवर्णे स्त्रीलिङ्गे, अनन्तरम् अन्य एक कपीशवर्णे नपुंसकलिङ्गे। कारणं वयं न चिन्तयामः अत्र 5 मध्ये लिङ्गभेदः नास्ति इति। न, लिङ्गभेदः अस्ति। 5 संख्यापदे पुल्लिङ्गरूपम् अस्ति, स्त्रीलिङ्गरूपम् अस्ति, नपुंसकलिङ्गरूपम् अस्ति, किन्तु समानरूपं। सः तु भिन्नविषयः, किन्तु रूपम् अस्ति। 5 तस्य पुल्लिङ्गरूपं 5, स्त्रीलिङ्गरूपं 5, नपुंसकलिङ्गं 5, किन्तु एकः भवति चेत् तत्र पुल्लिङ्गरूपम् एकः, स्त्रीलिङ्गरूपम् एकः, नपुंसकलिङ्गरूपम् एकम्। अनन्तरं 2 भवति चेत् तस्य पुल्लिङ्गरूपं 2, स्त्रीलिङ्गरूपं 2, नपुंसकलिङ्गरूपं 2। 3 भवति चेत् पुल्लिङ्गरूपं 3, स्त्रीलिङ्गरूपं 3, नपुंसकलिङ्गरूपं 3 इति वयं जानीमः। तन्निमित्तमेव अहं पुनः पुनः अत्र यदा पुनः पुनः पश्यामः तदा एव मनसि तिष्ठति, एतस्य आवश्यकता अस्ति। अनन्तरं 19 19 19 19। इदानीम् अत्र आगच्छामः। 5 बालकाः पठन्ति, 5 बालिकाः गायन्ति, 5 वाहनानि गच्छन्ति। अत्र बालकाः पुल्लिङ्गरूपं 5 एव, अथवा 5 बालकाः गायन्ति। पुनः 5 एव स्त्रीलिङ्गे अपि, अथवा 5 बालिकाः गायन्ति। पुनः 5 एव नपुंसकलिङ्गे 5 वाहनानि गच्छन्ति। स्पष्टम्? अस्तु, इदानीं समानमेव 19, कारणं 19 पर्यन्तम् इति कारणात् पुनः पुनः अहं लिखामि। 19 बालकाः, अत्र किमपि परिवर्तनं न भवति। बालकाः बहुवचन पुल्लिङ्गपदं, बालिकाः बहुवचन स्त्रीलिङ्गपदं, वाहनानि बहुवचन नपुंसकलिङ्गपदं, किन्तु अत्र 19 तु नित्य बहुवचनरूपमेव। अतः 19 समानरूपं स्वीकरोति इति कारणात् 19 बालकाः, 19 बालिकाः, 19 वाहनानि। अत्र किमपि कष्टं नास्ति। 20तः 99 पर्यन्तं संख्यावाचकशब्दाः स्त्रीलिङ्गशब्दाः। अस्तु, स्त्रीलिङ्गशब्दाः, तेन कारणेन अहम् अत्र पाटलवर्णेन लिखितवान् अस्मि। 20 एक स्त्रीलिङ्गपदं,
विंशतिः त्रिंशतिः एकविंशतिः नवविंशतिः अनन्तरं चत्वारिंशत् पञ्चाशत् षड्पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः नवनवतिः पर्यन्तं स्त्रीलिङ्गपदं शतं नपुंसकलिङ्गपदं सहस्रं नपुंसकलिङ्गपदं लक्षं नपुंसकलिङ्गपदं कोटिः स्त्रीलिङ्गपदम् इदानीं कोटिः तस्य पुल्लिङ्गपदमस्ति वा नास्ति लक्षं तस्य पुल्लिङ्गपदमस्ति वा नास्ति लक्षं तस्य स्त्रीलिङ्गपदमस्ति वा नास्ति नवनवतिः तस्य पुल्लिङ्गपदमस्ति वा नास्ति शतं पुनः तस्य स्त्रीलिङ्गपदं नास्ति पुल्लिङ्गपदं नास्ति शतं नपुंसकलिङ्गपदमेव ये सर्वम् इदानीं मनसि स्थापयन्तु विषयः अस्ति संख्यावाचकशब्दानां वचनव्यवस्था इदानीं लिङ्गं वयं दृष्टवन्तः लिङ्गं कथं वयं दृष्टवन्तः एकतः 19 पर्यन्तं त्रिषु लिङ्गेषु पदानि सन्ति समानं भवति चेदपि पदमिति वयं स्वीकुर्मः पदानि सन्ति अनन्तरं 20 तः 99 पर्यन्तं सर्व संख्यावाचक रूपं स्त्रीलिङ्गरूपमेव अनन्तरं शतं नपुंसकलिङ्गरूपं नपुंसकलिङ्गे भवति सहस्रं नपुंसकलिङ्गे भवति लक्षं नपुंसकलिङ्गे भवति कोटिः स्त्रीलिङ्गे भवति अस्तु इदानीं महोदय मम वदतु। पुस्तके शतं शब्द नपुंसकः पुल्लिङ्गश्च इति दत्तमस्ति तत्र एकः विषयः व्याकरणरीत्या पश्यामः चेत् अत्र पुल्लिङ्गः अपि अस्ति किन्तु व्यवहारे पुल्लिङ्गः अस्ति वा अत्यन्तं विरलः 0.001% अपि पुल्लिङ्गरूपं कोऽपि न वदति अतः तद् व्याकरणे यद् अमरकोशे उक्तम् इति कारणात् तत्र लिखितं वयं तु अस्माकं दृष्टिः अत्र व्याकरणपण्डिताः इति न वयं सम्भाषणं कर्तुं शक्नुमः चेत् तत्र वयं शतं वा सहस्रं वा नपुंसकलिङ्गे एव प्रयोगं कुर्मः अतः अहं वयं यदि पापुलर् रूपम् अस्ति तदेव वयं पठामः अस्तु भगिनि अस्तु महोदय धन्यवादः महोदय शतं नपुंसकलिङ्गपदम् इति कारणात् शतं बालकाः न वक्तुं शक्नोमि वा तद् तिष्ठतु इदानीं अहं सर्वं वदामि तदनन्तरम् अन्ते प्रश्नं पृच्छतु इदानीम् अहं वदन् अस्मि अत्र विषयाः सन्ति मध्ये पृच्छति चेत् केवलं भ्रमणमेव भवति अहं क्रमेण गच्छामि अतः कृपया शृण्वन्तु अन्ते भवन्तः प्रश्नं प्रष्टुं शक्नुवन्ति अन्तपर्यन्तं शृणोति चेत् भवतः प्रश्नस्य उत्तरं स्वयं मिलति एव अस्तु अहं यावत्पर्यन्तं लिङ्गविषये उक्तवान् इदानीं वचनविषये वदामि एकम् एकवचनं त्रिषु लिङ्गेषु अपि रूपाणि तु भिन्नानि तद् वयं दृष्टवन्तः एकः एका एकं द्वे द्विवचनं त्रिषु लिङ्गेषु अपि रूपाणि तु भिन्नानि अनन्तरं द्वौ द्वे द्वे भवति त्रीणि बहुवचनं सर्वं पश्यतु अत्र एकम् एकवचनं द्वे द्विवचनं त्रीणि बहुवचनं त्रिषु लिङ्गेषु अपि रूपाणि भवन्ति किन्तु रूपाणि भिन्नानि चत्वारि बहुवचनं रूपाणि भिन्नानि पञ्च बहुवचनं त्रिषु लिङ्गेषु अपि रूपाणि सन्ति किन्तु समानानि रूपाणि तद् 19 पर्यन्तं बहुवचनं त्रिषु लिङ्गेषु अपि रूपाणि 19 पर्यन्तम् इदानीं यदा 20 स्वीकुर्मः चेत् 20 एकवचनरूपं स्त्रीलिङ्गं समानमेव 30 40 50 60 70 80 90 99 पर्यन्तम् एकवचनं स्त्रीलिङ्गम् इदानीं शतम् एकवचनं नपुंसकलिङ्गं सहस्रम् एकवचनं नपुंसकलिङ्गं लक्षम् एकवचनं नपुंसकलिङ्गं कोटिः स्त्रीलिङ्गं कोटिः एकवचनं स्त्रीलिङ्गम् इदानीं वयं वचनं दृष्टवन्तः लिङ्गं दृष्टवन्तः एतत् दृष्टवन्तः इदानीम् अग्रे इदानीं विषयः अस्ति पश्यामः विशेषण विशेष्य भावः
पूर्वमेव अत्र पुस्तके लिखितमस्ति, वयमपि जानीमः, संख्यावाचकपदानि विशेषणानि, अत्र विशेष्यं भवति, अनन्तरं विशेषणं भवति। इदानीम् उदाहरणं पश्यामः। 20 बालकाः गच्छन्ति, 20 बालिकाः गच्छन्ति, 20 वाहनानि गच्छन्ति। एकैकवाक्यं शुद्धवाक्यम्, अत्र किमपि क्लेशः नास्ति। किन्तु अत्र पश्यतु, किञ्चित् एतत् विश्लेषणं कुर्मः। अत्र प्रथममध्ये 20 बालकाः गच्छन्ति इति वाक्यं स्वीकुर्मः चेत् अत्र 20 विशेषणम्, अनन्तरं बालकाः विशेष्यं, बालकाः विशेष्यं पुल्लिङ्गे बहुवचनं, विशेषणं 20 स्त्रीलिङ्गे एकवचनं। वयं पूर्वं किं पठितवन्तः? विशेषणं विशेष्यं समानलिङ्ग समानवचन समान सर्वं विभक्ति सर्वं वयं पठितवन्तः। इदानीम् अत्र भिन्नः अस्ति। 20 एकवचनं स्त्रीलिङ्गपदं, बालकाः बहुवचनं पुल्लिङ्गपदम्। अनन्तरम् अत्र आगच्छतु, 20 बालिकाः गायन्ति, पुनः द्वयमपि स्त्रीलिङ्गं, किन्तु 20 एकवचने अस्ति, बालिकाः बहुवचने अस्ति। किन्तु बालिकाः विशेष्यं 20 विशेषणं, बालकाः विशेष्यं 20 विशेषणम्। अग्रे पश्यतु, 20 वाहनानि गच्छन्ति, वाहनानि बहुवचनं नपुंसकलिङ्गरूपं, 20 विशेषणं तस्य एव, वाहनानि तस्य एव विशेषणं, किन्तु 20 एकवचनं स्त्रीलिङ्गम्। एतदेव अत्र अहं लिखितवान् अस्मि। अग्रे गच्छामः। अत्र वयं पूर्वमेव पठितवन्तः, यत् लिङ्गं यत् वचनं या च विभक्तिर्विशेष्यस्य तल्लिङ्गं तत् वचनं सा च विभक्तिर्विशेषणस्यापि इति एकः श्लोकः अस्ति। एतदेव नियमः। यत् लिङ्गं यत् वचनं या च विभक्तिः विशेष्यस्य, विशेष्यम् अत्र बालकः अथवा बालकाः विशेष्यम्, अनन्तरं 20 विशेषणं, तल्लिङ्गं तत्वचनं सा च विभक्तिः विशेषणस्यापि अत्र उल्लङ्घनं भवति। उपरि सूचितस्य नियमस्य उल्लङ्घनम् अत्र संख्यावाचकशब्दानां विषये भवति इति मनसि संशयः उत्पन्नः भवति। महिला अपि इदानीं तदेव पृष्टवती। अत्र समाधानं मिलति। समाधानं विशेषणानां विषये अवलोकनं कुर्मः। इदानीं किञ्चित् विशेषणविषये वयं पश्यामः। विशेषणानि द्विविधानि भवन्ति। यावत्पर्यन्तम् एकविषये विशेषणविशेष्य भावः एव वयं ज्ञातवन्तः। इदानीमेव तस्य एक अग्रिम अन्यभागः अस्ति, तस्मिन् विषये इदानीं वयं पश्यामः। विशेष्य आश्रितानि विशेषणानि, नियतलिङ्गानि विशेषणानि। विशेषणम् अस्ति, विशेष्यम् अस्ति। प्रथमः किम् इत्युक्ते विशेषणं विशेष्य आश्रितः, आश्रितं विशेषणम्। अन्य विशेषणं नियतलिङ्गविशेषणम् इति द्विविधा विशेषणानि भवन्ति। इदानीं विशेष्य आश्रितानि विशेषणानि कानि? उदाहरणार्थं यदा अस्माकम् अवगमनार्थम् अहं लिखितवान् अस्मि। उत्तमः, उत्तमा, उत्तमम्। उत्तम प्रातिपदिकम्, उत्तमः पुल्लिङ्गे भवति, उत्तमा स्त्रीलिङ्गे भवति, उत्तमं नपुंसकलिङ्गे भवति, वयं जानीमः। एतत् विशेष्य आश्रित विशेषणं। तादृशमेव सुन्दरः, सुन्दरः, सुन्दरी, सुन्दरम्। उन्नतः, उन्नता, उन्नतं। वामनः, वामना, पुरातनः, पुरातनी, पुरातनं। कृशः, कृशा, कृशं। ह्रस्वः, ह्रस्वा, ह्रस्वं। दीर्घः, दीर्घा, दीर्घम् इति बहूनि सन्ति। एते सर्वे विशेष्य आश्रितानि विशेषणानि। तत्र विशेष्यं यत् लिङ्गं स्वीकरोति, विशेषणं तद् लिङ्गं स्वीकरोति। विशेष्यस्य वचनं यत् भवति तदेव विशेषणस्य, विशेषस्य विभक्ति एव विशेषणस्य विभक्तिरूपं सर्वं भवति। अस्तु, इदानीम् अन्यभागः अस्ति किल, नियतलिङ्गानि विशेषणानि।
विशेषणं द्विविधा भवति विशेष्य आश्रित विशेषणं नियतलिङ्गविशेषणम् अत्र संख्यावाचकशब्दाः नियतलिङ्गविशेषणानि 20 28 सर्वं लिखितवान् 30 40 60 67 96 100 सहस्रं लक्षं कोटिः इत्यादयः संख्यावाचकशब्दाः नियतलिङ्गकाः कः अर्थः कोटिः इत्युक्ते स्त्रीलिङ्गमेव तस्य पुल्लिङ्गपदं नास्ति तादृशमेव त्रयशीतिः इत्युक्ते स्त्रीलिङ्गपदमेव तत्र पुल्लिङ्गपदम् ईक्वलन् पुल्लिङ्गपदं नास्ति अतः ये सर्वे नियतलिङ्गकाः संख्यासु दशान्ताः विंशत्यादयः इति विभागद्वयं भवति अतः एवं पूर्वमेव उक्तवान् 19 पर्यन्तम् एकः गणः 20 आरभ्य अग्रे विद्यमान संख्यावाचक पदानि अन्यगणे द्वितीयगणः इति उक्तवान् अतः सामान्यवदति ये किमु किपि तादृशम् अत्र भवतु अथवा कोरोना पूर्वं कोरोना परं तादृशं किमपि एक विभजनम् अत्र अस्ति अत्र दशान्ताः दशान्तगणः संख्या मध्ये दशान्तगणः इत्युक्ते एकतः 19 पर्यन्तं दशान्तगणः एकतः 19 पर्यन्तम् अत्र एक मध्ये एक तो दशान्तः नास्ति किन्तु तथापि दशान्तगणे भवति 3 4 5 सर्वं यद्यपि दशान्तः न किन्तु दशान्तगणे भवति अनन्तरं 10 11 सर्वं दशान्त एव तत्र किमपि नास्ति किन्तु एकतः 19 पर्यन्तं दशान्तगणे भवति अनन्तरं 20 अग्रे सर्वं 20 आदेयः गणः 20 आदेयः गणः 20 आदेयः गणः एकः गणः अनन्तरं दशान्तगणः इति एकः गणः एकतः 19 पर्यन्तं विद्यमानाः शब्दाः दशान्ताः इति कथ्यते दशान्ताः नियतलिङ्गकाः न दशान्ताः नियतलिङ्गकाः न अतः दशान्ताः संख्यावाचकाः विशेष्यम् अनुसृत्य रूपं स्वीकरोति स्पष्टं दशान्ताः विशेषण विशेष्य भावं यथावत् प्रकटयन्ति अनन्तरं विशेष्यस्य लिङ्गं स्वीकृत्य अत्र विशेषणस्यपि लिङ्गं भवति किन्तु 20तः अग्रे विद्यमानाः सर्वे संख्यावाचकशब्दाः नियतलिङ्गकाः अतः ओवर्रैडिङ्ग् पवर्स् भवति यदा नियतलिङ्गकाः विशेषणानि भवन्ति तदा विशेषण विशेष्ययोः समानलिङ्गता समानवचनता च न दृश्यते तदापि संख्यावाचकशब्दाः विशेषणानि एव इदानीं स्पष्टं जातम् इदानीं किमपि सन्देहः अस्ति चेत् पृच्छतु अतः 20 बालकाः गच्छन्ति 20 बालिकाः गच्छन्ति 20 वाहनानि गच्छन्ति शुद्धमेव यद्यपि 20 बालकानां विशेषणमेव 20 बालकाः गच्छन्ति अनन्तरं 20 बालिकाः गायन्ति बालिका शब्दस्य एव तद् विशेषणं किन्तु तथापि बालिकाः अत्र बहुवचने अनन्तरम् अत्र 20 एकवचने अस्ति कष्टं नास्ति अनन्तरं 20 वाहनानि गच्छन्ति पुनः तत्र बहुवचनम् अनन्तरम् अत्र एकवचनम् अत्र 20 स्त्रीलिङ्गपदम् अनन्तरं तत्र वाहनानि नपुंसकलिङ्गपदम् अतः 20 तस्य नपुंसकलिङ्गरूपं तस्य बहुवचनरूपं न 20 एव तत् तिष्ठति कारणं तादृशविशेषणविशेष्यभावः नियतलिङ्गविशेषणेषु न भवति एकः सन्देहः अस्ति यदा अन्वयं कुर्मः तदा 20 इति पदमस्ति चेत् स्त्रीलिङ्गम् एव लेखनीयं वा? आम् स्त्रीलिङ्गम् एकवचनम् इति लेखनीयं 20 अस्तु अस्तु महोदय पञ्च अस्ति चेत् पञ्चन् पुल्लिङ्गं न तद् पञ्च मध्ये विशेष्यम् अनुसृत्य एव लेखनीयं
पञ्च प्रातिपदिकं पञ्चन् एव वा त्रिषु लिङ्गेषु? पञ्चन् प्रातिपदिकं। पुरातनी शाटिका, पुरातनं वस्त्रं, पुरातनः वृक्षः। महोदय कथम् आ भवति कथम् ई भवति कोऽपि सूत्रः अस्ति वा? यदा स्त्री प्रत्ययद्वयं भवति, टाप् ङीप्, ङीप् कुत्र भवितव्यं, टाप् कुत्र भवितव्यम्, एतत् सर्वं व्याकरणविषयः। व्याकरणं वयं यदा पठामः अष्टाध्यायी अथवा लघुसिद्धान्तकौमुदी तदा वयम् अवगन्तुं शक्नुमः। किन्तु तादृश इदानीम् अवसरः नास्ति। यदा वयं पठामः तावत्पर्यन्तं किं कुर्मः, तावत्पर्यन्तम् अध्यापकः यत् वदति तद् स्वीकुर्मः, अथवा पुस्तके यत् लिखितमस्ति तद् वयं स्वीकुर्मः। इदानीं गीतापारायणं वयं कुर्मः। श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। श्लोक नंबर 31। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुत्थात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्म्यम् संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते। भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु। उत्तमं भगिनी। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्।